केनचित् उपजीव्यादि वैकल्येन मेधा अ, मेधा दौर्बल्येन यदवा अन्नवस्त्रादि वैकल्येन ब्रह्मज्ञाने ब्रह्मज्ञानं न आसाद्यते। तो तत्र तेषां निवृत्त्यर्थं कश्चित् उपायान्तरः साधकेन न आसादनीयः। किन्तु ब्रह्मविद्यायाः उपासनाद्वारेणैव प्रतिबन्धानां अ, निवृत्तिः स्यात्। और तदनन्तरं स्वयमेव तत्र कूपनिखानकन्यायेन तत्र कूपनिखानकः यः कूपं निखनति स इदानीं कूपात् जलं निर्गच्छति तेनैव तस्य धूलि और तत्र मलादीनां धूलि पांसु इत्यादीनां भवाकरणं तेनैव निखनितेन जलेन भवति। तो तत्र अन्यत् क्वपि जलादिकम् अन्यत्र स्मतारित्यस्तेन शुद्धिः न क्रियते। एवमेव यः ब्रह्मविद्याम् आशिषादिशति ब्रह्मविद्यायां ब्रह्मविद्यायां यः दीक्षितः तेन विद्यामन्तरेण अन्यः कश्चित् उपायः न करणीयः। एवं हंसः सोऽहम् इत्यादि विद्यायाम् अजपा सोऽहम् इति हंसः सोम उभयता आरोहक्रमेण मूलाधारात् सहस्रारपर्यन्तं यदानीं दलात् दलम् और पद्मात् पद्मं यदानीं भगवती कुण्डलिनी उत्थाप्यते तदानीं हकारः आदौ भवति। एवमेव सहस्रारात् मूलाधारपर्यन्तम् अवरोहक्रमेण सकारः आदौ भवति। तो एवं यः दीक्षितः तेन अन्यत् किमपि रोगादि प्रशमनार्थम् और तत्र अन्यत् कश्चित् उपायान्तरः तेन न आसादनीयः। किन्तु विद्यायाः एव तावत् विद्यामेव तत्तत् कामनाभेदेन यदि आराध्यते तर्हि तेन तस्य प्रतिबन्धेषु अवगतेषु स्वयं तस्य विवेकवैराग्यपरिपाकपुरस्सरं ज्ञाने अधिकारः जायते। ज्ञानं च आसादते तेन स तु कृतकृत्यः भवति। अत एव येषां यद्यपि ब्रह्मात्मैक्य प्रतिपादनपराणां मन्त्राणाम् अभिकाम्ये विनियोगः स्यात् इत्येव। तो तत्र अयमेवाभिप्रायः यत् येषामेव मन्त्राणां काम्ये विनियोगः स्यात्। योगे नैव दहेदम्हः। तत्र अम्हः योगी यदानीम् उत्तरोत्तरभूमिकासु आरुरुक्षति तेन योगिना योगेनैव प्रतिबन्धानां पाप्मनां दाह इत्यस्य कृते पृथक् कश्चित् कृतचान्द्रायणादिकं न करणीयम्। स तु योगेनैव दहेदम्मः। तद्वत् रोगादीनां कृते अपि औषधिसेवनं पथ्यसेवनं योगिनां कृते न विधीयते। योगिना किं करणीयं? योगिना धारणापर्यन्तं पृथ्वी अप तेज वायु ज्वरार्तेन योगिना तस्य पित्तलेन योगिना अपां धारणया कफा प्राचुर्येण प्राचुर्य योगिनाः तद्विपरीत प्रतिपक्ष भावनया धारणया वा रोगाणाम् और अंतरायाणां प्रशमनं करणीयम्। तद्वदिहापि इष्ट्वा दिनेशमदपीठगतं तथैव व्योमस्थितं परिवृतावरणं विलोक्य अष्टोत्तरं शतमथ प्रपयेत् मनुन्तं पूर्णोदकं निजकरेण पिधाय पात्रम्। इतर अर्घ्यादि अर्घ्यदानविधानम् अत्र वर्तते। अर्घ्यं कथं दद्यात् तत्र नित्यमर्घ्यं नैमित्तिकम् अर्घ्यम् और कश्चित् पुरश्चरणाङ्गत्वेन पुरश्चरणाङ्ग अर्घ्यं तस्य अर्घ्यदानम् अर्घ्यानां प्रकारः तत्र जानुभ्यां धरणे स्पृष्ट्वा अर्घ्यपात्रं मामस्तकम् उद्धृत्य भगवते भानवे योर्घ्यः दीयते तस्य अर्घ्यस्ततु मन्त्रपुरश्चरणाङ्गत्वं तस्य विनियोगः वर्तते। प्रतिदिनं यत् एकः प्रातः सन्ध्यायाम् आर्द्रायां भूमौ यद्वा जले मध्याह्ने शुष्कभूमौ आयाह्ने विशुष्कभूमौ तत्तद् दिशा इत्यादि विचारपूर्वकं यत् अर्घ्यं दीयते तद् दैनन्दिनम् अर्घ्यम्। रविवासरे यद् दीयते तद्भवति नैमित्तिकं काम्यं वा। अथ वदाम्यजपामनुवोत्तमम् अथ नित्यशुद्धमनन्यमक्षरपदं मन्त्री भवेद् योगदा। एवं हंसमन्त्रेण
यद्वा ह्रीम् इति पूर्वकं हृल्लेखापूर्वकं हंसमन्त्रेण यौ भानवे तत्र भानु इत्यनेन अत्र भानुमण्डलमध्यस्था भगवत्यै यतर्घ्यं दीयते भगवत्या तत्र अर्धाम्बिकेशमनुशम्भुराश्रयामि यद्वा उद्यद्य वा किं वर्तते हरिलेखाया ध्यानं वर्तते भुवनेश्वर्याः उद्यद्भानुसहस्रकान्तिमरुण ओमां शिरोमालिकां न ये तो अस्मिन् वर्तते दिव्या ध्यानं वर्तते बालरविद्युतमिन्दुकिरीटां तुङ्गकुचां नयनत्रययुक्तां स्फेरमुखां वरदाम्बुज पाशा भीतिकरां प्रभजे भुवनेश्वरी ये भुवनेश्वरी अंबिकायाः सूर्यमण्डलमध्ये ध्यानं कुर्वतः यतर्घ्यदानं भवति तस्यैव अत्र प्रसङ्गः वर्तते तो अस्य अजपाजपमुत्तमम् अजपाजपस्य अवान्तरफलं किम् अजपाजपस्य ब्रह्मात्मैक्यप्रतिपादनं तु सर्वं फलम् आत्मलाभात् परो लाभः नास्ति इति कवयो विदुः सर्वलाभात् सर्वाधिकः लाभः भवति आत्मलाभः आत्मलाभे सति सर्वं आत्मलाभस्य अवान्तरफलं सर्वम् अंजसैव प्राप्यते फलानि अंजसैव प्राप्यन्ते किन्तु यदि आत्मलाभः नास्ति तत्र तस्य फलान्तरमपि तत् मुख्यं न भवति किन्तु मन्दानां रोचनार्थं और ये तत्र आत्म साक्षात्काराय बद्धपरिकराः सन्ति तेषाम् अन्यत्र विक्षेपादिभ्यः क्वचित् अन्यत्र प्रवृत्तिः न स्यात् इति कृत्वा तेषां ब्रह्मात्मैक्यप्रतिपादनपराणाम् अपि मन्त्राणां किं वर्तते काम्यप्रयोगः विधीयते एकीकृत्य समस्तवस्तनुगतान् आदित्यचन्द्रानलान् वेदाद्येन गुणात्मकेन सगुणान् आकृष्य हृल्लेखया सर्वं प्रतिमथ्यतामपि समावष्टभ्य हंसात्मना नित्यं शुद्धमनन्यमक्षरपदं मन्त्री भवेत् योगतः तो अत्र 20तमे श्लोके अस्य पारमार्थिकं फलं दत्तं शून्यं नित्यं शुद्धमनन्यमक्षरपदं योगतः मन्त्री अस्य मन्त्रस्य जापकः योगतः मन्त्रयोगस्य प्रभावेण स तु आत्मनः शुद्ध नित्यशुद्ध बुद्ध मुक्त स्वभावम् आत्मनः प्राप्नोति अतवदाम्य जपामनुमुत्तमं सकल संसदीयापन साधनं दुरितरोगविशापहरं नृणाम् इह परत्र च वाञ्छित सिद्धिदम् तो एतावता ये हरिल्लेता ये विहगावलोकनन्यायेन अस्माभिः किञ्चित् पृष्ठतः गत्वा किमधीतम् आसीत् तस्य पुनरावलोकनं कृतम् तदनन्तरम् अजपाजपस्य आसीत् अजपाजपे सकारः इन्दुद्वयोदितसुधारसपूर्ण सारण सम्बन्ध बिंदु सुसमेधितमादिबीजम् संचिन्तयो मनुमिमं भजते मनस्वी स्वात्मैक्यतोऽथ दुरितैः प्रतिमुच्यते सौ अस्य कृते एका द्यूहा भवति दोहा इति देशभाषायां तदुदाहरितम् आसीत् अस्माभिः सम्मुखो हि जीव मम जवहि जन्मकोटि अघनाशय तव हि सामुख्येनैव एककोटि जन्मपर्यन्तं सञ्चितानां पाप्मनां तत्क्षणात् नाशः भवति तो पाप्मनाम् उदयः कुतस्मात् भवति पाराङ्मुखेन इदानीं जीवः भगवत्पराङ्मुखः तदानीं तस्य निसर्गतः एव पापसु तस्य प्रवृत्तिर्भवति आभिमुख्यकरणाय एव ये सकार हकार हकार सकार इति स्वात्मा भेदेन विमर्श प्रत्यवमर्शार्थं भवति मंत्रः इन्दुद्वयोदित सुधारसपूर्ण सारणं सकारः पादौ संबंध बिंदु समेधितमादिबीज हकारः संचिन्त्य यो मनुमिमं भजते मनस्वी स तत्क्षणात् स्वात्मैक्यतोऽथ दुरितैः प्रतिमुच्यते सौ यस्य मनः
ब्रह्मणि यस्य मनः स्थैर्यं क्षणं प्राप्नुयात् एकस्मिन् उपनिषदि वर्तते एक क्षणमात्रमपि यः आत्मनः नित्यशुद्धबुद्धमुक्तस्वभावे एक क्षणपर्यन्तमपि यस्य अवस्थानं भवति स तत्क्षणात् सर्वेभ्यः अनादिजन्मसञ्चितेभ्यः देहाभिमानजन्येन जीवाभिमानजन्येन परमात्मैक्य तत्र संशय विपर्यास और संशय विपर्यास प्रमाणगत संशयः प्रमेयगत संशयः एतेषां प्रसक्तेभ्यः पाप्मना तत्क्षणात् स प्रमुच्यते स्वात्मैक्यतो अथ दुरितैः प्रतिमुच्यते सौ अन्यत्र तो पाप्मना यदा न पापमकार्षं तद्रात्र्या तद् किं वर्तते प्रातः संध्यायां प्रातःकालीनं पापं नश्यति सायं संध्यानं दैनन्दिनं नश्यति मध्याह्न संध्यायां यद्वा दुश्चरितं मया सर्वं पुनन्तु मामापोसताञ्च प्रतिग्रह स्वाहा तो येषां पाप्मनां क्षमणं संध्यादिभिः अपि भवति पुनश्च पाप्मा भवन्ति पाप तेषां प्रायश्चित्त इत्यादीनां तारतम्यं तदानीमपि न विरमति केवलं ब्रह्मात्मैक्येन तत्र अश्लेषा किं सूत्रं किं वर्तते रामचन्द्रमहाभाग तदधिगमये अश्लेष विनाशौ पूर्वापरयोरगयो एवम् आचार्य एवम् तदधिगमये अधिगत्या अधिगम समकालिकम् एव सर्वेपि यतो हि आत्मनः आत्मनि कर्तृत्वं न शक्यते केनापि आरोपितम् और अनात्मनः कर्तृत्वेन आत्मनः लेपः न भवति तो एवं ब्रह्मात्मैक्य ज्ञाने सकृदपि ज्ञाते सर्वेभ्यः प्रमुच्यते व्योमानुगेन वसुधां बमुचा सदा सा सदा मा प्रद्योतमानस विनिस्तृत शीत रुगभ्याम आराधिता दहन चंद्र लसन महोभ्याम रोगापमृत्यु विषदाह रुजः प्रयाण तो ब्रह्मात्मे केन पाप्मा और यदि कदाचित तत्र समाधिं कुर्वतां विघ्नान् यायान्ति वै वला यदि समाधिषु प्रविष्टः योगी यतो हि प्रकृतिः तान् पुनः ततः समाधि इत्यस्मात् व्युत्थाने पाशादिभिः तान् बध्नाति अत एव रोग किं सन्ति ते अन्तरायाः यथा ज्ञानमार्गे हठयोगे राजयोगे एव अन्तरायाः भवन्ति व्याधिस्त्याननिद्रालस्य प्रमाद अविरति भ्रान्तदर्शनादयः भ्रान्तदर्शनानि ते अन्तरायाः चित्त विक्षेपादिभिः चित्तविक्षेपसः भव अन्तरायाः भवन्ति तो येषां प्रशमनार्थम् अपि कश्चित् उपायान्तरं न आसादयेत् यदा रोग इत्यादीनां कृते कश्चित् मृत्युञ्जय रोग इत्यस्य कृते कश्चित् औषधि चिकित्सा इत्यादिकं एषु न प्रवृत्तः न स्यात् अपमृत्युव्यावर्तनाय कश्चित् स्तोत्रपाठादौ प्रवृत्तः न स्यात् किं मे मृत्युः करिष्यति विष इत्यादीनां कृते ये तस्य ये भवन्ति ये विषं नाशयन्ति मन्त्रादिप्रयोगेन गारुडी विद्यां नाभ्यसेत् रुजः इत्यस्य कृते कश्चित् अन्यत् उपायान्तरं नाश्रयेत् तत्र सादृश्यं स्यात् औन्मुख्यं च स्यात् ब्रह्मात्मैक्य पराणां मन्त्राणाम् एव विनियोगेन ब्रह्मात्मैक्ये प्रतीपानां निराकरणं कुर्यात् इत्यस्य अभिप्रायः आराधिता दहनचन्द्रलसन्महोभ्यां रोगापमृत्युविषदारो रुजः प्रयान्ति हकार सकार हकार इत्यादीनां ध्रुवमध्ये और यबिन्दुः तेन दीपितम् आदिबीजं हकार मूलाधारस्य इति न्यासक्रमो ये अपि अनेनैव सूचितं विसर्गात्मने नमः इत्यादयो न्यासक्रमः अर्थात्
सोहम हंसः नमः इत्यादि मंत्राणां विनियोगेन प्रयोगेन रोग अपमृत्यु विष इत्यादीनामपि निराकरणं भवति। और सकृत एव यदि स्वात्मा भेदेन विपगमः भवति तो तेन पाप्मनां नाशः अंजसैव जायते। अनुलोम योगमाह उक्तेषु व्योमानुगा इति अमा बिंदुना स विनिः श्रिता। अमा बिंदुः तेन हकारे हकारः पूर्वं कृत्वा तस्य उपरि बिंदुः एव अत्र बिंदुः एव अत्र अनुस्वारः अनुस्वार एव अत्र इन्दु इति पदे निर्दिष्टम्। तत् मूर्धचन्द्राद् गलन्तम् इति हंसाण्डकाररूपं श्रुतपरमसुधं मूर्धचन्द्राङ्गलन्तं नीत्वा सौषुमणमार्गं निशितमतिरतः व्याप्नवोदेहोपगात्रं स्मृत्वा संजप्य मन्त्रं फलितविषशिरो रुक्स्वरो ज्वरोन्मादभूता अपस्मारादेश मंत्री हरति दुरित दौर्भाग्यदारिद्र्यदोषैः। तत्र काम्य प्रयोगश्च वर्तते। तो तत् हंसाण्डाकार रूपं हंसस्य अंडसदृशम् अंडाकारः द्वादशान्ते यद्वा मूर्धनि द्वादशान्ते अथवा ब्रह्मरन्ध्रे तं ध्यात्वा चन्द्राद् मूर्धचन्द्रात् तादृशं चन्द्ररूपं ध्यात्वा तस्मात् अमृतस्रावः भवति इति भावयन्। ये भावयन्त्यमृतवाहिभिरश्मिजालैः आप्यायमान भुवनामृतेश्वरीं तां ते लङ्घयन्ति ननु मातरलङ्घनीयां ब्रह्मादिभिः सुरवरैरपि कालकक्ष्याम्। ये अमृतवाहिभिः अमृतं वहति इति अमृतवाहि अमृतवाहिभिः अंशुजालैः ये भवतीं भावयन् भवतां भवत्याः भावनां कुर्वन्ति सुषुम्ना इत्यादि मार्गेण तत्र अभिषिञ्चन्तीम् आप्यायन्तीं नाडीजालम् आप्यायन्तीं भगवतीं ध्यायन्ति तेषां ते लङ्घयन्ति ननु मातरलङ्घनीय ब्रह्मादिभिः अपि कालकक्ष्या उल्लङ्घयितुं न शक्यते। एभ्यापि चतुर्दशसहस्रेण अहर्ब्रह्माणमुच्यते। चतुर्युगीनां परिवर्तिते सति ब्रह्मणः एकः दिवसः विद्यते। एवं ब्रह्मणः पितामहसहस्रेण विष्णोस्तु घटिका स्मृता। एकसहस्र ब्रह्मणः ब्रह्मा परिवर्त्यन्ते। विष्णोः एकस्मिन्नेव घटिकायाम् एकसहस्र ब्रह्मा परिवर्त्यन्ते। तो इमेपि कालचक्रस्य वशगाः सन्ति। किन्तु यः भगवत्या अमृतेश्वर्याः एवं विधं यत्र अमृतेश्वरी ध्यानम् एव चन्द्राद् गलन्तं सौषूणमार्गं नीत्वा श्रुतं विनिःसृतं परमसुधं परमामृतं नीत्वा सौषुम्णमार्गं नीत्वा निशितमतिरथ व्याप्नति उपगात्रं तेन सुषुम्ना इत्यनेन पिला और सुषुम्ना त्रिसुषु एव आप्यायन्तीं भगवतीम् अमृतरूपिणीं ध्यात्वा तदनन्तरं चतुर्दश नाडीषु नाडीजालं व्याप्नुवतीं भगवतीं ध्यात्वा तदनन्तरं सप्ततिसहस्र नाडीं स्व अमृतवाहिभिः अमृत स्रावेण प्लावयन्तीं यदि साधकः योगी वा ध्यायति तस्य पलित उत वार्धक्ये यत् वली पलित इत्यादीनि जायन्ते तत्सर्वं नश्यति। विषजन्यं ये विष स्थावर जंगम इत्यादि जन्याबाधा जायते। शिरोरुक् यदस्ति शिरःस्थूलं मति आयुर्वेदे बहु प्रकाराः सन्ति तेषामपि विनाशः भवति। ज्वरः उन्मादः अपस्मारः इत्यादीन् मन्त्री हरति। एतेषां निराकरणं भवति दुरितदौर्भाग्यदारिद्र्यदोषैः। दुरितेभ्यः प्रमुच्यते दौर्भाग्यमपि नश्यति दारिद्र्यमपि नश्यति। योगी आढ्यः सुसम्पन्नः स्त्रीसम्पन्नः भवति।
विधाय लिपि पंकजम मनुयुतोल्लसितकर्णकं निधाय घटमत्र पूरयतु वारिणा तन्मुखं विधाय शशिनाथमन्त्रयुतवामदोस्ता पुनः सुधायितरसैः सुसाध्यमभिषेचये तज्जलैः। आगमे द्विप्रकाराः भवन्ति, एक साधिकारः परार्थं स्वार्थं वा। तो हितावता स्वार्थं यत् क्रियते अनुष्ठीयते तस्य निरूपणं कृतम्। इदानीं परार्थं यत् क्रियते, परार्थं यदा आचार्यः शिष्याय शिष्यं यथा अनुगृह्णाति तद्भवति परार्थम्। आचार्यः कुलाचार्यः यजमानस्य यथा बाधादिकं दोषबाधादिकं निवारयति तद्भवति परार्थम्। अस्मिन् श्लोके परार्थं कथं करणीयम् इति प्रतिपाद्यते। लिपिपङ्कजं विधाय अष्टदलकमलं विलिख्य तस्य मनुयुतोल्लसत्कर्णिकं निधाय तस्मिन् मनुयुतः अत्र हंसस्सोम इत्येव मनुयुतं भवति। तादृशं कर्णिकां विधाय तस्मिन् घटं स्थापयेत्। घटं स्थापयेत्। घटानन्तरं तन्मुखं जलेन वारिना पूरयेत् वारिना तन्मुखं। वारिना तन्मुखं विधाय शशिनाथमन्त्रयुतवामदोष्णः पुनः तदनन्तरं अच्छा, वामहस्तेन तं घटं पिधाय आत्ममन्त्र, अत्र आत्ममन्त्र इति पिधाय शशिनात्ममन्त्रयुतवामदोष्णा पुनः अस्मिन् यद्यपि अस्माकम् अन्यत्र श्रीक्रमे आत्ममन्त्र इति आत्माष्टाक्षरमन्त्र एव तत्र आत्ममन्त्रम् इति अभिप्रेतम्। तथापि हंसः यद्वा सोऽहम् इति आत्ममन्त्र एव अत्र वर्तते। पिधाय शशिनात्ममन्त्रयुतवामदोष्णा वामास्तेन आत्ममन्त्रेण तं घटं पिधाय सुधायितरसे तेन वंहंसा इत्यादि मंत्रस्य जपपूर्वकम् अमृतीकृतेन जलेन स्वसाध्यम् अभिषेचयेत्। तस्य अभिषेकेन नारी नरो वा विधिनाभिषिक्तो मन्त्रेण तेनेति विशद्वयोत्थैः रोगैस्तथाङ्घ्रिप्रभवैर्विमुक्तश्चिराय जीवेत करणैर्विशुद्धैः। तो नरः स्त्री वा पुरुषः वा अनेन विधिपूर्वकं यदि यस्य अभिषेकः क्रियते अनेन मन्त्रेण अभिमन्त्रितेन जलेन तो रोगैस्तथाधिप्रभवैर्विमुक्तः आधिभिः आधिजन्यैः रोगैस्तथाधिप्रभवैः व्याधयः भवन्ति शरीरजन्या रोगा तेषां मन्त्र औषधि चिकित्सादिभिः तेषां प्रशमः भवति। आधिजन्यः रोगः भवति मानसिकसन्तापजन्यानां रोगाणाम् अपि अनेन अभिषेकेन प्रशमः भवति करणैर्विशुद्धैः। सुचिराय जीवेत् एवं एभ्यः तस्य आधयः व्याधयश्च नश्यन्ति चिरं जीवति और शुद्धकरणानां शुद्धिः भवति अवहित करणेन्द्रिय संचारवान् भूत्वा चिरं जीवति। तो एवं अस्य हंसम् आत्माष्टाक्षर मंत्रस्य ब्रह्मात्मैक्येन ब्रह्मात्मैक्य प्रतिपादकेभ्यः मंत्रेभ्यः ऐहिकान् अपि काम्यप्रयोगान् अपि साध्यन्ते इति भगवतः भाष्यकारस्य अभिप्रायः। करेण तेनैव जलाभिपूर्णं प्रजप्य मंत्री करकं पिधाय। करकम एक अस्मात् ये कुंभ इत्यस्मात् किञ्चित् लघुमानं भवति। सकोरा यद्वा शराब इति देशभाषायां संस्कृत पर्यायः शरावः और करकः करमण्डल कमण्डलु इत्यपि पर्यायः।
करेण तेनैव जले तेनैव जलाभिः पूर्णं प्रजप्य तत्करकं पिधाय हस्तेन तेनैव नाम वामहस्तेनैव सुधायितैस्तैः विषिणं निषिञ्चेत् विषं निहन्यादपि कालः। विषिणम् अर्थात यह विषार्तः विषेण अभिभूतः तम अमृतीकृतेन जलेन तस्य अभिषेकेन निहन्याद् यद्यपि कालकूटं विषेण ग्रस्तः किं न स्यात् स तु तत्क्षणात् तस्य विषः नश्यति। गदितं निजपाणितलं विषिणः शिरसि प्रविधाय जपे जलैषितधिः शिरसि प्रविधाय जपे जलैषितधिः। निजपाणितलं विषिणः नाम यः यस्य विषेण ग्रस्तः तस्य शिरसि स्वहस्तं निधाय जले शितधिः एकाग्रचित्तेन एकशतवारं ये हंसमन्त्रः हंसस्तोम यद्वा वम अमृतबीजयुक्तं वम हंसा इति मन्त्रम् एकशतवारं जपेत् जले यत्र शितधी इति तत्र संज्ञावाचक शितधी इति निशितेन एकाग्रेण बुद्ध्या मनसा वा अचिरात् प्रतिमोचयते विशतो मतिमानयत खल्वदष्टम्। यदि अचिरात् विशतः तस्य विषं नश्यति यदि तक्षकेन अपि दष्टः किं न स्यात् तस्य विषं तत्क्षणात् नश्यति। मतिमान् समतिमान् बुद्धिमान् मतिमान् दीक्षेत इति स्मृतिषु तर्हि एव प्रोक्तम्। अवहिताः सन्ति तत्र सर्वं मन्त्राणाम् अवधानपूर्वकं व्यग्रचित्तः हतो मन्त्र स्वयं व्यग्रः मन्त्री यदि स्वयं व्यग्रः अन्यान् उपकर्तुं न शक्ष्यते। एकाग्रचित्तः सन् मन्त्री विषम् अपि नाशयितुं शक्नोति। इत्यजपामन्त्रविधिः सम्यक् सम्प्रोक्तः संग्रहेण मन्त्रिवराः यं प्राप्य सकल वसु सुख धर्म यशो मुक्ति भाजस्यो अरुणा शिखिदीर्घयुता हृल्लेखा श्वेतया युतानन्ता प्रोक्तः सर्वप्रयोजनानां तिलकस्तु यथार्थवाचको मंत्रः। तो शितधीः अत्र शिखी भवति रकारः दीर्घा भवति आकारः अरुणः भवति हकारः अत्र हराम इत्यनेन इस्यानन्तरं हृल्लेखा तदनन्तरं सः अर्थात हराम ह्रीं स्वः एवं तिलकमन्त्रं भवति। अस्य मन्त्रस्य विधानं तिलकमन्त्र इति भवति। तस्य शारदा तिलके आकाशाग्निदीर्घेन्दुयुक्तं भुवनेश्वरीं सर्गान्वितो भृगुरुभानो त्रक्षरो मनुरीरितः। इत्यक्षरः मनु शारदा तिलके अस्य एवं विधा ध्यानम् अस्य न्यासः गुह्याद आचरणतलं कंठादागुह्यमागलान्तं वान्तं विन्यस्य मंत्रवर्णान् क्रमेण मंत्री करोतु चांगात्। गुह्याद आचरणता गुह्यम आरभ्य आचरणतलं राम कंठाद गुह्यम कंठाद गृह्य पर्यन्तं हिरि वृल्लेखा आगलं कान्तं कंठात उपरि भवति सः। तो एवं मंत्रवर्णान् विन्यस्य क्रमेण मंत्री अंगानि करोतु अंगुष्ठाभ्यां कर्णीभ्यां शिर सर्वेभ्यः ज्ञायते। हृदयाय नमः शिरसे स्वाहा शिखाय वश तत्र राम ह्रीं हंसः राम ह्रीं स्वाहा एभ्यः त्रिभिरेव षडङ्गन्यासः द्विद्विवारम् द्विवारम् आवर्तितेन करङ्गादिन्यास षडङ्गन्यासं कुर्यात्। ध्यानं किम् अरुणसरोरुह त्रिदिगरुणो अरुणसरोज युगलधरः करिकलिताभयवरदो द्युतिबिम्बो मितभूषणस्थितो स्फु इनो वतुः। इनः सूर्यः वह भोलादीन् द्युतिबिम्बयुतो अमितभूषणः ज्वाज्वल्यमानः किरीटकेयूरमहारनिष्कैर् मण्योत्तमालङ्कृत सर्वगात्रः इत्यादिवत् एवं विधः इनः भगवान् सूर्यः वह भोलादीन् पातु रक्षतु। अरुण सरोवरः अरुण कमलोपरि संस्थितः त्रिदृग अरुणः ललाटनेत्रं वरुणं दक्षिणेत्रं वरुणं वामनेत्रं वरुणं। तो नेत्रत्रययुतः अरुण सरोवर युगलधरः दोर्व्याम् अरुण सरोजं धारयन् सरोज युगलं धारयन्
अपरेण कलिताभयवरदः। एकेन तेन तृतीयेन वरदानं वरद मुद्रा और चतुर्थेन अभयम्। एवं द्युतिबिम्बोमितभूषणस्त्विनो सूर्यः वह अवतु। कृतसन्दीक्षो मंत्री दिनकरलक्षं मनं जपे जुहिया। गुरोः सकाशात् दीक्षामवाप्य एनं मन्त्रं 12 वारं 12 लक्षपरिमितं जपेत। तद्दशांशम् अवनादिकं कुर्यात्। तत्र सहस्रमन्नैः सकृदैर्वा त्रिमुधराप्लुतैः तिलैः प्रागभिहितेन विधिना पीठाद्यं प्रतिविधाय तत्र पुनः विन्यस्य कलशमस्मिन् प्रपूजयेत्। अणिमपि सावरणं तरणिं सूर्यम् अपि सावरणम् अर्थात् तस्य ये दण्डी मुण्डिये केचन सूर्यस्य भगवता रश्मयः भवन्ति, अङ्गदेवता भवन्ति, तासां सकाशं पूजनं कुर्यात्। मण्डलं निर्माय होमं विधाय तस्य मध्ये मण्डलं निर्माय मण्डले घटादिकं घटस्थापनादिकं कृत्वा सूर्यं भगवन्तम् अर्चयेत्। अंगै प्रथमावरणं ग्रहे द्वितीयो। प्रथमै अंगैः अत्र हृदय शिराशिखा कवच नेत्रास्त्र प्रथमावरणं। द्वितीयावरणं ग्रहे द्वितीयः। तो चंद्रमा चंद्र कुज गुरु शुक्र शनिश्चर राहु केतु इत्यादिभिः नवग्रहेभ्यः द्वितीयावरणं। तृतीयम् आशेषे। आशानाम् ईशाः इंद्राग्नि यम निर्दि वरुण वायु कुबेर सोम ईशान ब्रह्मानंद एभ्यः तृतीयावरणं। मुख्यतर गंध सुमनो धूपाद्यैकृत भक्ति नम्रमना रागादि दिशा संस्था शशि बुध गुरु भागवा क्रमेण स्युः। तो ये कृतभक्ति नम्राः कृतभक्ति नम्रमनाः भगवतः सूर्यस्य परितः नक्षत्राणां ग्रहाणां अधिपः सूर्यः वर्तते इत्यादित्यहृदयादौ सर्वेभ्यः स्तूयते। तो सर्वे कृतभक्ति नम्राः प्रागादि दिक्षु शशि बुध गुरु भार्गव क्रमेण स्थिताः। और आग्नेयादि दिक्षु धरणि मंदा अहिकेतवः अहिकेतवः राहु और केतु। शुभ्रसित पीत शुक्लवस्ता रक्तासित धूम्र कृष्णा क्रमशः चंद्राद्या केत्वंता वामोरुण्यस्त वामकर वामोरे वामोरौ वामकरम निधाय ते चंद्रादि सर्वे केतवंता ग्रहा भगवता सूर्यनारायणस्य परितः दिक्षु विदिक्षु च भक्तिनम्राः भगवन्तं भगवतः सन्निधौ स्थिताः सन्ति। अपरकराभय एकं वामोरुन्यस्तः अपरेण अभयमुद्रां दत्त। ये वरदा अभयमुद्रा विकृतमुखो हि कराहितांजलियुक्तः। विकृतमुखो अहिः कराहितांजलियुक्त दंष्टो ग्रास्यो मंदः सवर्ण अत्रैषां विकृतमुखो अहि राहु। राहु विकृतमुख के कराहितांजलियुक्त दोर्भ्याम् अंजलिं बद्ध्वा विकृतमुखः राहुर्भवति। दंष्टा उग्रास्यो मंदः। ये दंष्ट उग्रास्याः दंष्टान् उद्घाटयन् मंदः शनिः। सवर्ण सदृश अंशुक आदि भूषण सर्वे सवर्ण सदृश अंशुक कंजुकादि ये उत्तर वामांग उत्तरी आदि भूषणादिभ्यः शोभायमानाः एतान् ग्रहान् सम्पूजयेत्। विधिना विधिवत गोरचनादिकैदप्यै दद्याद अर्घ्यं रवये मंत्रौ निजवांछिताप्त्यै मुक्त्यै। रवौ रवये अर्घ्यं दद्यात्। तो अत्र बीज विशेषः अर्घ्येऽपि हंसस्सोऽहं युगौ युक्तौ बीजं। तत्र पुनः अत्र हंसस्य एव आगतः प्रसङ्गः। तत्र ह्राम्रीं हंसा इत्यनेन वापि अर्घ्यं दातुं शक्यते। यद्वा मन्त्री निजवाञ्छिताप्तये मुक्त्यै अर्घ्यं रवये मन्त्री अर्घ्यं दद्यात्। प्रणवादित्वं जपे तत्र दिनकरलक्षं 12 लक्ष परिमितं प्रणवादिः। ओम अत्र ह्रीं सः ओम ह्रीं सः इति मंत्रस्य जपं कुर्यात्। ह्रां ह्रीं सः तो अनेनैव अर्घ्यं दद्यात्।
गोरोचना लसति वैष्णवराजिरक्तौ शीताख्यशालिवरवीरजवा कुशाग्रां श्यामागतण्डुलयुतांशयधा प्रलाभं संयोज्य भक्तिभरतोऽर्घ्यविधिर्विधेय। अर्घ्यविधिः तत्र अर्घ्यपात्रं यथामानं भक्त्या भक्तिनम्रः सन् गोरोचना असित गोरोचना असति गोरोचना तिलेन सह बैनवराजिः बैनवः बैनवराजिः दूर्वा रक्त शीत शाली शाली करवीर जवा कुशाग्र नहीं बैनवराजिः बैनवराजी इति नाम गोरोचना कृष्णतिल वंशयव ये वंशलोचन इति भवति बैणवराज रक्तशीताख्य रक्तशीताख्य बैणवराजी अत्र बैणवराजी इत्यस्य अर्थः वंशलोचन इत्येव कृतं वंशयवः और राजी बैणव वंशरवः राजी राई रक्त और श्वेत चंदनद्वयम् शाली करवीर करवीर पुष्प जवा पुष्पम कुश कुशाग्रान श्यामागतंडुला इत्यादिभिः युक्तम यथा प्रलाभम तत्र यथा प्रलाभम ये उत्तम पक्षे तानाहत्य अर्घ्यम निर्मीयते और अन्यथा यथा लाभः संयोज्य तत्र भक्तिभरतः भक्तिभावः अत्र अत्र मुख्य यथा प्रलाभम संयोज्य भक्ति भरतोर्घ्य विधिर्विधेय। ये अर्घ्य अर्घ्य निक्षेप्यानाम वस्तूनाम अत्र लिख्यते यथा लाभेन वा और ये एते एभ्यः वा एवं अर्घ्यपात्रं सम्पूर्य किं क्रियते कृत्वा मण्डलम् अष्टपत्रलसितम् अष्टदलमण्डलं निधाय निर्माय तस्य कर्णिकायां पत्राग्रेषु कुम्भनवकं निधाय पत्राग्रेषु नवकुम्भान् अर्थात् अष्टमण्डलं यदि क्रियते तो एकं नवमः मध्ये कर्णिकायां स्थाप्यते। तो एवं कुम्भनवकं संस्थाप्य जलेन जलैः पूरयित्वा तस्य क्रमशः ग्रहान् अभिसमाराध्य अभिषेकक्रियां कुर्यात्। ग्रहवैकृतानि विलयं यान्त्यस्य लक्ष्मीः भवेत्। तो एवं नवकुंभ घटस्थापनपूर्वकम् एकैकस्मिन् घटे मध्ये कर्णिकायां सूर्यं भगवन्तम् अन्यत्र दिक्षु भवति चंद्रमा बुध कुज और भृगु और विदिक्षु भवति मंगलः मंगलः शुक्रः शनिः राहु केतु दिक्षु विदिक्षु एतान् तेषु घटेषु आवाह्य और तेन यदि कश्चित् ग्रहग्रस्तः अविषिञ्चेत् तस्य ग्रहबाधा नश्यति। कुर्याद् वै ग्रहवै कृतानि विलयं यान्त्यस्य लक्ष्मीः। गृहाणां बाधा विलयं यान्ति विकृतिः नश्यति और अर्थः लक्ष्मी च प्राप्यते। तो एवं अर्घ्यदान विधानम् अर्घ्यं कथं दीयते अर्घ्ये किं किं निक्षिप्यते मण्डलम् अष्टदल मण्डलं निर्माय तस्य घटस्थापनं कृत्वा ग्रहग्रस्तानां ग्रहशान्तिः कथं भवति। ये ग्रहशान्तिर्भवति गृहशान्तिः न ग्रहपरिवृतमिष्ट्वा पूर्वकृत्वा दिनेशं परिहुत निजरक्षे वैकृति वैगृहाणां शुभमतिमुपरागे चंद्रभानुवो खभे वा रिपुनिपजभये वा घोररूपे गदे वा अर्घद्विजाङ्घ्रिप मयूरकपिप्पलाद्वा सोदुम्बराः खदिरशम्यभिदा सदूर्वा दर्भ्याभयाश्च समिधोष्टशतं सर्पिरहविर्घृतयुता पृथगैव च स्युः। तो एवं दिनेशं गृह नक्षत्रादिगृहादिभिः परिवृतं प्रतिहुत निजर्क्षै वैकृति वै गृहाणां स्वग्रह इत्यादीनां यदानीं बाधा भवति
तदानीं शुभमतिः उपरागे उपरागे चंद्रग्रहणे सूर्यग्रहणे खभे स्वभे स्वजन्मनक्षत्रे रिपुजन्मनक्षत्रे घोररूपे गदेवा यदि अविचारिकादौ रिपुवादा नक्षणा नाशाय शत्रोः नक्षत्रे घोररूपे गदे व्याधिग्रस्त यदानीं व्याधिना पीडिता स्यात् अर्कद्विजाङ्घ्रिमयूरकपिप्पला वा सौदुम्बरा एभ्यः अष्टदल अर्क आक् मन्दार इत्यस्य द्विजाङ्घ्रिः भवति पलाश ब्रह्मवृक्षः मयूर पिप्पला इत्यादीनाम् औदुम्बर खैर खदिर शम्य दूर्वा एभ्यः येषां समिद्भिः अष्टोत्तरशतं होमं कृत्वा सर्पिर्हविर्घृतयुता पृथगेव च सोमादीनां दिशि दिशि समाधाय वह्निं यथावत् सर्वेषां यथोक्त दिक्षु विदिक्षु च सोम इत्यादीनां ग्रहाणां अग्नि मन्ये तत्र अग्न्याधानं कृत्वा तदनन्तरं सम्यक् कृतवती मुदं यान्ति सर्वे गृहाश्च तदनं यदानीमेभ्यः समिद्भिः होमः क्रियते तत्तद् गृहाणां यत् समित्काष्ठं भवति तेन होमे तेन यदि होमः क्रियते चेत् तेन सर्वे गृहाः मुदं यान्ति सर्वे गृहाः सन्तुष्टाः प्रसन्नाः बाधां न कुर्वन्ति युद्धे सम्यक् जयमभिरुजः शान्तिमायुश्च दीर्घं कृत्या शक्तिं भजति पुनरेकत्र वा सर्वहोमा ये सर्वहोम एकत्र होमा वा कुर्यात् सर्वहोमाः यदि एकस्मिन्नेव वह्नौ सर्वेषां गृहाणां तत्तद्मन्त्रिभ्यः आहुतयः दीयन्ते तर्हि ते सर्वेपि सम्यक् यजमपि रुजः रोगाणां शान्तिर्भवति दीर्घायुर्भवति कृत्या शक्तिः नश्यति अपगच्छति और अनेन विधिना अमुना विधिनार्चना हुताद्यै प्रवजयद्यो दिनशो नरो दिनेशं मणिभिः सधान्यैष्टधान्यवर धनैष्टधान्यवर्गैः परिपूर्णावसतो भवेच्चिराय तो अनेन मंत्रेण अनेन अर्चना विधिना यः उभयतः दिनेशं भगवन्तं सूर्यं आराधते तस्य गृहं तदैव चिराय मणिः रत्न धनधान्य इत्यादिभिः और तस्य आवसतः तस्य गृहं तदैव परिपूर्णं भवति इत्याद्यन्त आर्य सूर्यार्णा मेधा रेचिकया गुण यत्तयोष्टाक्षरस्तोक्तः सौरस्तरवार्थसाधकः देवभागऋषिः तस्य गायत्री छन्द उच्यते आदित्यो देवता चास्य कथ्यन्तेऽङ्गान्यतो मनोः सत्यब्रह्म विष्णुरुद्रे साग्निभिः सर्वैः संयुतैः तेजोज्वाला मणिहुं पट्वाहान्तैः अङ्गमाचरे इदानीम् आदित्यं भास्करं भानुं रविं सूर्यं दिवाकरम् इत्यस्य अग्रे और आदित्य अष्टाक्षर गृहीत अष्टाक्षर मंत्रस्य अनुष्ठान विधि तस्य फलम और तस्य अग्रे अस्य विस्तरः अग्रे भविष्यति तस्श्वः द्रक्ष्यामः अत्र ये पुष्पांजलि मंत्राणां गणेश ग्रह नक्षत्र योगिनी राशि रूपिणी देवी मंत्रमयीं नौमि मातृकां पीठ रूपिणी प्रणमामि महादेवी मातृकां परमेश्वरीं काल हल्लो हल्लोल्लोल कलनाशमकारिणीं एतावता अस्माभिरधीतम् इदानीं यदेकादशम् आधारं बीजं कोणत्रयोद्भवम् एकादशम् आधारम् ऐकारः ए ऐ ओ औ ए ऐ लिरि इत्यस्य उत्तरवर्ती एकारः ह्रस्वं भवति तद्भवति दशमः एकादशं भवति एकादशमः तद् ऐकारः त्रिकोणाकृतिर्भवति शारदालिप्यक्षरे त्रिकोणं निर्माय तस्य वामभागे एका ऋजु दीर्घरेखा दीयते एवं एकारः लिख्यते अतएव साम्यतया एकार इत्यस्य पर्यायः त्रिकोण एव आगमशास्त्रे प्रसिद्धः बीजं कोणत्रयोद्भवम् तत्र त्रिकोणोद्भवं कोणस्य त्रिषु कोणेषु यद् बीजं जायते
त्रिकोणत्रयोर्भवं ब्रह्माण्डादिकटाहन्तं जगदत्यापि दृश्यते। तस्मिन्नेव सम्पूर्णं ब्रह्माण्डादिकटाहन्तं तत्सर्वम् अस्मिन्नेव अंतर्भूतम्। अनाश्रितादि कालाग्नि रुद्रांतं तां निस्सामान्य प्रसिद्ध वैभवां बीजं कोणत्रयोर्भवं जगदद्यापि दृश्यते। अग्रे वक्ष्यति अकचटादि तटोन्नद्ध पैशाक्षर वर्गिणीं ज्येष्ठांग बाहुरिति पृष्ठ कटिपाद निवासी। अकचटादि तद बीजं कोणत्रयोर्भवम् अर्थात अस्य ये वाग्भव बीजस्य त्रिकोणस्य एव तत् त्रिकोण इति त्रिकशास्त्रे तत्र ज्ञानेच्छा क्रियात्मकत्वात् वामाज्येष्ठा रौद्रात्मकत्वात् यद्वा ब्रह्म विष्णु रुद्रात्मकत्वात् अथवा पश्यन्ति वैखरी मध्यमा पश्यन्ति रूपत्वात् त्रिकोणोद्भवं शक्तित्रयात्मना वा तत्र भवति सा योनिः सर्वदेवानां नेत्रतन्त्रे शक्तीनां चाप्यनेकधा अग्निशोमात्मिका योनिस्तस्या सर्वं प्रवर्तते। अत्र योनिः इति पदेन योनिः अपि त्रिकोणपर्यायः। योनिः त्रिकोणपर्यायः एकादशः ए वर्णः स्वरः त्रिकोणपर्यायः और अन्य त्रिकोण इति ज्ञानेच्छा क्रिया इति त्रिकम् अपि त्रिकोणः। अनेनैव त्रिकोणेन ज्ञानेच्छा क्रिया वामाज्येष्ठा रौद्र्यात्मना वामाज्येष्ठा रौद्री अंबिका इति रूपेण अस्य त्रिकोणेनैव सम्पूर्णं सृष्टिप्रपञ्चं सृज्यते। अनुत्तरानन्दचितीच्छाशक्तो नियोजिते त्रिकोणम् इति तत्राहुः विसर्गामोदसुन्दरम्। त्रिकोणम् इति अस्य तन्त्रालोके त्रिकोणम् इत्यस्य पर्यायः विसर्गः। विसर्गामोदसुन्दरं त्रिकोणम् इति प्राप्। अनाश्रितादि कालाग्निरुद्रान्त षड्त्रिंशत् तत्त्वात्मकः। प्रथमः भवति कालाग्निरुद्रः और अंतिमः भवति अनाश्रितः। एवं एषु एव भुवनेषु अर्थात अष्टोत्तर भुवनेषु षट्त्रिंशत् तत्त्वानि अनुस्यूतानि भवन्ति। तस्य कार्य प्रसरेण महाशक्तिरूपेण बीजात्मना च इत्थम् उभयात्मना महायोगिभिः अनुभव अपरामुखैः सर्वदा दृश्यते इति अस्माभिः तद्दिनम् अधीतं। कालाग्नित्रिकोणस्य एतावता षट्श्लोकपर्यन्तं भगवत्याः त्रिकोणात्मकम् और अग्रे कामकलात्मकत्वम् अग्रे वक्ष्यति। इदानीं भगवत्याः वर्णमयं रूपम् अस्मिन् प्रतिपाद्यते। अगजटादि ततोन्नद्ध पयशाक्षरवर्गिणी। तो भगवती वर्णादिरूपेण आ का चा टा ता एभ्यः उन्नद्ध और पयशाक्षरवर्गिणी अवर्गः कवर्गः चवर्गः टवर्गः तवर्गः उन्नतः और पवर्गः यवर्ग यरलवः अंतस्थः और यथाक्षर शकारादि ऊष्माणाः हलक्षमण्डली ये सर्वं भगवत्याः रूपाणि सन्ति। और भगवत्याः स्थूल विग्रहे ज्येष्ठांग उत्तमांगे अवर्गः अर्थात अकारः मूर्धनि आकारः ललाटे इकारः दक्षिणेत्रे ईकारः वामनेत्रे उकारः दक्षकर्णे उकारः वामकर्णे एवं कपोलयोः नासापुटयोः ओष्ठयोः दन्तयोः जिह्वाग्रे और जिह्वामूले कंठे एवं उत्तमांगे ज्येष्ठांगे अर्थात उत्तमांगे शिरसि स्वराः भवन्ति। भगवत्या ये न्यासं कुर्वन्ति तेऽपि भगवत्याः स्वरूपाणि सन्ति। भगवत्या एव प्रतिकृतयः। ते ये ज्येष्ठांगादौ एतेषाम् अकचटादि वर्गाणां न्यासं कुर्वन्ति तेऽपि भगवत्याः अनुरूपा जायन्ते। स्वान्तरनिवासिनी अस्य अर्थः एवं क्रियते प्रणमामि इत्यस्य उत्तरत्र सम्बन्धः। तामीकाराक्षरोद्धारं षकाराक्षररूपिणीं ज्येष्ठाङ्गभावरि कृष्णपरिवास तामीकाराक्षरोद्धारां सारासारां परात्परां प्रणमामि महादेवी परमानन्दरूपिणीम् इत्यस्य पूर्वश्लोकः अस्य श्लोकसम्बन्धः एवं भवति।
अस्य अग्रिमेण सम्बन्धः वर्तते। अत्र प्रणमामि इति उत्तरत्तरसं ज्येष्ठाङ्गम् उत्तमाङ्गम् अगनशब्दो बाहुपादयोः सम्बध्यते। बाहुअग्रं पादाग्रं चेति पादयोः पादयोः और पादद्वय पृष्ठनाभिजठराणि लक्ष्यन्ते स्वान्तं हृदयम्। अयमर्थः हम विमर्श प्रथमकला अनुत्तरप्रसराष्टवर्ग सामान्य अष्ट अवयव तत्तद्वर्गाष्टक रूप परामृष्ट तत्तद्विशेष अवयवां यत्थम् अक्षरात्मिकां देवीं मातृकां प्रणमामि सम्प्रदायक्रमेण तत्तद्वर्गस्य तत्तद् वर्गस्य परामर्शक्रमः। तत्र सम्प्रदायक्रमेणैव एतेषाम् अगचटर् इत्यादीनां परामर्शक्रमः। अत्र तदुक्तम् अभियुक्तम् अकच इति कानन इति च अकचटादि ततोन्नद्ध पैशाक्षरवर्णी ज्येष्ठाङ्गबाहुकृष्ट कटिपादनिवासिनि। यस्य अकचटादि तटोन्नद्ध इत्यादि केशपादादिवासिनी इत्यन्तेन तत्र कटिपादनिवासिनी इत्यर्थः अर्थरत्नावलीकारमते केशपादादिवासिनीम् इति उक्तम्। केशपादादिव पादम् आरभ्य केशपर्यन्तम् उन्मनी नादान्तकला भवति केशं व्याप्नोति। तत्र केशपादनिवासिनी न तु पूर्वमुक्तं सम्प्रदायक्रमेणैव इति अन्तेन सप्तमसूत्रेण वर्णक्रमस्य अकचटतपा यक्ष अक्षर भेदित अष्टवर्गात्मकवशिन्यादिष्टशक्त्यादि स्थानभूतेन शिरोबाहुहृदय पृष्ठयोनि पार्श्वद्वया खेन पूर्वेष्टकात्मना दिव्या शरीरेण अवस्थानम् इति सूचयति। अथवा अक्षराणां न्यासस्थानं सूत्रयति इति तात्पर्यम्। अक्षरार्थः स्पष्टः। क्यों जी बॉबी जी स्पष्टं भवति न वा? जी स्वामी चरण ताम् इत्यादि परमानन्दरूपिणीमित्यनेन अष्टमसूत्रेण दर्शन सर्वस्वभूत कामकलां दर्शयति। ये ताम् इत्यस्य सा एव कामकलात्मिका भगवती अगचटतपादि अगचटतप यशादिरूपेण अक्षरात्मिका भूत्वा तत्तत् स्थानेषु निवसति इत्येव अस्य पौर्वापर्यसङ्गतिः वर्तते। ताम् ईकार तां देवीं प्रणमामि इति अन्वयः। तां देवीं कथं भूताम् इत्यपेक्षायां तद्गुणान् विष्णष्टि ईकाराक्षरोद्धाराम्। तस्य ईकाराक्षरोद्धारो यस्याः सा ईकारः कामकल आदिक्षान्त विसर्गलालसतया तासां तुयि आतुय अकारम् आरभ्य क्षकार पर्यन्त अक्षरां स्वरूपेण या उल्लसति तासां या तुरीया भगवति यतीव गोपनीयं वर्तते। यतो हि अस्य जपादिकम् उच्चारणादिकं न भवति। स्वतः स्वरसतोपि कामकलात्मकेन कामकलात्मिका भगवती सम्पूर्णं विश्वप्रपञ्चं व्याप्नोति। एकः श्लोकः वर्तते देव्याः स्तुतौ यन्निध्ये तव कामराजमपरं मन्त्राक्षरं निष्कलं तत्सारस्वतमित्यव इति विरलः कश्चित् बुधश्चेत् भुवि आख्यानं प्रतिपर्वसत्यतपसां यत्कीर्तयन्त्यो द्विजाः प्राणम्भे प्रणवास्पदं प्रणयितानि त्वोच्चरन्ति स्फुटम्। एवं कस्मिंश्चित् प्रलुप्तायां ऋग्वेदस्य प्रलुप्तायां शाखायां वेदस्य तस्य प्रतिशाखे वेदोच्चारणं यथा इदानीम् ओङ्कारः शुक्लयजुर्वेदीयानाम् ओङ्कारं प्रणवं पूर्वमुच्चार्य व्याहरति तदनन्तरं सावित्रीं त्रिपदीम् अथोच्चार्य वेदपाठः समारभेति तत्र विधानं वर्तते। तद्वद् ऋग्वेदीये ईंकारं पूर्वतः कृत्वा वेदातर्ये लिखितं प्राणम्भे प्रणवास्पदं प्रणयिता नीत्वोच्चरन्ति स्फुटम्। प्रणवसदृशः अस्य बहुमाहात्म्यं वर्तते।
तो तत्र ककार लकार वर्ज्या या कामकला तत् कश्चित् विरलः कश्चित् बुधश्चेत् महत् सारस्वतं वर्तते, किन्तु अस्य ज्ञाता कश्चिदेव महान् सारस्वतः भूमण्डले वर्तते। तो तस्य ताम् ईकाराक्षरात् ईकाराक्षरोद्धाराम् अस्य ईकार अक्षरस्य उद्धाररूपिणीं या भगवती वर्तते सा ईकाराक्षरोद्धारा। तो विद्यान्तर्गतवर्णस्येष स्तुतिरित्युक्तेश्च विद्यात ए ई तत्र तृतीयं ये ककारादि में एक अकादि विद्यायाम् ईकारः तृतीयः चतुर्थाक्षरः भवति। अत्र ईकारे उद्धारो यस्या सा ईकाराक्षरोद्धारः। षष्ठश्लोके तैरेव विद्यान्तर्गतवर्णस्य एषा स्तुतिरित्युक्तेश्च त्रिकोणाक्षरस्य आदिविद्यायाः विद्यायाम् अभावेन एतद्विषयीभूतविद्यान्तर्गतवर्णस्तुतेः अनुपयोगात् केषाञ्चित् येषां केषाञ्चित् मते मूल पंचदशी इत्यस्य तृतीयः वर्णः ईकारः तस्यैव अत्र स्तुतिः वर्तते इति यावत् तत्र अप्रासङ्गिकत्वात् तस्य अनुपयोगः ईकाराक्षरस्य उद्धारो यस्य ऋल्लेखायाः तामिति भुवनेश्वरी परत्वेन व्याख्यानो विनातीव स्वरसम् तत्र ऋल्लेखायाः अपि हृल्लेखा अन्तर्भूतस्य ईकारस्य अपि अत्र प्रसङ्गः नास्ति इति हेतुबन्धकारः। अत्र इदम् अवधेयं विद्यानन्देन 12 श्लोकी व्याख्याया उक्तं द्वादश श्लोकी एवं सकील संप्रदायानुसारेण व्याख्यातानि सूत्राणि। तत्र द्विप्रकाराः संप्रदायाः सकील संप्रदायाः निष्कील संप्रदायाः तानि तानि व्याख्यायन्ते इति एवमेव सर्वत्र च प्रथमं सकील संप्रदायानुसारेणैव व्याख्याति सूत्राणि तदनन्तरं निष्कीलेन। ये अयं नाम ये तत्र शिवानन्दनाथ अथवा अक्षराणां न्यासस्थानं तदतीति तात्पर्यम् अक्षरार्थः स्पष्टः। भवति रहस्यार्थः अत्रापि येषां वर्गाष्टकानां वशिन्यादि अष्टशक्तीनाम् अधिष्ठानभूतत्वात् शिरोबाहुरुपष्टपादयोनि तत्र अप्रसिद्धत्वात् तत्र शिरोपाद वशिन्यादीनां श्रीचक्रन्यास इत्यन्यत्र भवति। वामजानु हनुः दक्षस्तने वामोदर भागजठरे दक्षोदर जठरे वामजठरे पुनः स्तने एवं भवति न्यासस्थानम्। अन्यत्र भवति मूर्धानम् आरभ्य गुह्यपर्यन्तं वशिन्यादि वाग्देवतानां। काचित्सु पद्धतिषु षट्चक्रेषु मूलाधारादिषु अपि वशिन्यादि वाग्देवतानां न्यासः विधीयते, किन्तु केशपादादिवासिनीम् इत्यादि क्रमेण तु न क्वापि प्रसिद्धम्। अतएव यत् वशिन्यादि वागष्टकानाम् अत्र अभिप्रायः वर्तते इति प्रसङ्गस्तु क्षोदक्षमः। ताम् इत्यादि परमानन्दरूपिणीम् इत्यनेन अष्टमसूत्रेण सर्वदर्शन सर्वस्वभूतकामकलां दर्शयति। अतीव गोपनीयत्वात् कामकलायाः एवत्र अभिप्रायः इति। तामीकाराक्षरोद्धारां यस्याः उद्धाराः वेदाश्रितयः ईं शृणोत्यलकगुं शृणोति इत्यादि वैदिकेभ्यः मन्त्रेभ्यः यईं शृणोत्यलकगुं शृणोति श्रुतिश्रुतश्रद्धेवं ते वदामि आत्मसूक्ते भी वर्तते वेदे। और अस्य वाम सूक्ते भी अस्य कामकलायाः मुखं बिन्दुं कृत्वा कुचैव मधस्तस्य तदधो अगार्धं ध्यायेत्यो हरमहिते मनोदकलाम् इति अस्य वाम सूक्तेपि अस्य रिल्लेखा कामकलायाः तत्र केचन वाममार्गिणः यद्वा कौलमार्गिणः अस्य उद्धारम् एकेन अस्य वाम सूक्तेन अस्य वाम सूक्तस्य कस्मिंश्चित् मन्त्रविशेषे कश्चित् मन्त्रविशेषेपि अस्य
उद्धारः भवति इति लिखितं तर्हि एव ईकाराक्षरोद्धारम् अक्षरोद्धाराम् इति उक्तम्। ईकाराक्षरे उद्धारो यस्याः सा ईकाराक्षरोद्धारा। अर्थात ईकार उद्धारे तत्र निगूढितः तत्र गूहितोऽयं कूटाक्षरैः गोपितः यः वर्णः अक्षरः तस्य उद्धारः ईम् इत्यनेन ईङ्कार इत्यनेन इति रूपेण भवति। प्रसरभूमिं मंत्रविद्याक्षर वेद शैव वाम कौलत्रिकादौ साक्षात् कारणतया साररूपा तामीकाराक्षरोद्धारां सारात् सारम सारात् सारम सारां परात् परम साररूपा ये सर्वेषां सारः भवति। तर्हि एव एकस्मिन् कश्चित् मन्त्रे सारदा सारं ददाति इति सारदा सारः भवति तस्य संक्षेपः निष्कर्षः। तो सारात् तस्य निष्कर्षस्यपि सारभूता। मंत्राणां मातृका देवी शून्यानां शून्य साक्षिणी और किम वर्तते बॉबी भट्ट मंत्राणां मातृका देवी शून्यानां शून्य साक्षिणी ज्ञानानां चिन्मयातीता शून्यानां शून्य साक्षिणी। तो अत्र मातृकाक्षरेण तत्र मातृकाक्षराणाम् अपि सारभूता। तो तस्यापि सारभूता मातृकाक्षराणां सारभूता हि अहमर्थः तस्यापि तस्य अहमर्थस्यापि सारभूता सारात् सारां परात् पराम्। अत्र परात् पराम् और परापराम् इति द्विधो अर्थः स्वीकृतः जनेभ्यः। परात् परां परापराम्। यतो हि परात् पराम् इति उक्ते सति परात् परात् परतरं किमपि न भवति। परात् परतरं नहीं, परात् परतरं न भवति। यदि परात् परतरं स्यात् तस्यापि परतरं किमपि अन्यत् स्यात् एवम् अनवस्थादोषः स्यात्। रामचन्द्रमहाभागः परात् परतरं नहि इति उपनिषत्सु प्रोक्तम्। तो परात् परं परात् पराम् इति अव्यक्तात् अव्यक्तात् पुरुषात् अव्यक्तात् पुरुषः परः पुरुषात् न परं किंचित् सा काष्ठा सा पराजय। सा काष्ठा सा परागति। पुरुषात् अर्थात् परात् परः पुरुषः तस्य परतरः किमपि नास्ति। एवं तादृशीं सरसोदितपराशक्तिरूपां शिवात्मकां परां वाचम् इत्यर्थः। अत्र तुरीय इति पदेन पृथ्वीधराचार्येण अस्य मन्त्रस्य व्याख्यानावसरे तुरीय इति वैखरीम् आरभ्य तुरीय इति भवति परावाक्। प्रथमा वैखरी, द्वितीया मध्यमा, तृतीया पश्यन्ति, चतुर्थी तुरीया परावाक् इत्यर्थः कृतम्। तत्र तुरीया वाक् तत्र प्रमाणं च दत्तं। चत्वारि वाक्परिमिता पदानि तानि विदुर्ब्राह्मणाः ये मनीषिणः गुहात्रीणि निहितानि गयन्ति तुरीयं वाचो मनुष्या वदन्ति। तो अत्र मतभेदः भवति न वा रामसलैमहाभाग? तुरीयं वाचो मनुष्या वदन्ति तत्र तुरीयम् इति तु वैखरी इति सिद्ध्यति अनेन मन्त्रेण। जी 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 सामान्यवाचाः केचन कञ्चित् अंशमेव मनुष्याः प्रयोगं कुर्वन्ति सर्वं मूलमंशं तु अवशिष्टमेव। तुरीयां वाचं मनुष्याः वदन्ति। तानि विदुर्ब्राह्मणाः ये मनीषिणः मनुष्येषु ये मनीषिणः ब्राह्मणाः ते पश्यन्ति मध्यमा परावाचं जानन्ति। अन्ये तु अन्यमनस्काः अनवहिताः तुरीयां वाचं तुरीयं वदन्ति। जी तो अत्र पृथ्वीधराचार्येण यत् तस्मिन् अर्थः कृतम् आदिक्षान्तविलासलालसतया तासां तुरीया तुया। तो तुरीया वाक् इति तुरीयाक्षरं मन्मते तु तुरीयाक्षरम् एव ईङ्काराक्षरः तस्यैव अत्र प्रसङ्गः चलति। तामीकाराक्षरोद्धारां सारात् सारां परात् पराम्। अत्र विसर्गः न दत्तम्। ये तु गोपनीयत्वात् रहस्यस्य तत्र बिन्दुः नास्ति।
ईकाराक्षर उद्धारम्। जी हाँ। यदि तत्र तुरीयादितानि कामकलाबीजस्य तुरीय कामकला एव भवति। तत्र तस्मिन् भुवनेश्वरी स्तोत्रे यत् तुरीया इति परावाक् इति पर्यायः स्वीकृतं तत्तु मन्त्रेणैव विखण्ड्यते। तुरीयां वाचं मनुष्याः वदन्ति। तत्र तुरीयानां वैखरी इति चतुर्थी वैखरी इति अभिप्रेतम्। अत्रापरत्वं भावानां मनात्मत्वेन भासनात् हन्तया आच्छादनात् परापरदशा ही सा। वो परापरा तामीकाराक्षरोद्धारां सारात् सारां परात् परां यद्वा परापरां तत्र परा भवति तस्मिन् परा भवति परता अहन्ता हन्तया आच्छादनात् अपरा और अपरत्वं भावनाम् अनात्मत्वेन भासना अपरत्वम् अनात्मत्वेन भासनम् अपरत्वं परत्वं भवति पराहन्तया आच्छादना। तो तत्र भगवती परा अवस्थायाम् अपि परावस्थायाः हेतुः और अपराया अवस्थाया हेतुभूता अपि भगवती एव। भगवती नाम ये तुरीय रूपिणी परमानंद रूपिणी इंद्रियजन्य व्यष्टिभूत आनंद विप्रुषाम महासमुद्रस्थानीयत्वात् यच्छ्रुतिः तस्यैवानन्दस्य अन्यानि भूतानि मात्रामो जीवन्ति परमान परापरां तामीकाराक्षरोद्धारां सारासारां परात्परां परमानंद रूपिणी परापरां परमानंद रूपिणी। उत्तर परापराम इति ये इंद्रियजन्य व्यष्टिभूतान आनंद विपुरुषात् महासमुद्रस्थानीयत्वात्। तो अत्र इंद्रिय सृक्चंदनवनितादि विषयेन्द्रिय सन्निकर्ष जन्य आनंद विपुरुषां तत्र विपुरुषत्वं येषां वर्तते परमानंदापेक्षया सृक्चंदनवनितादि विषयेन्द्रिय सन्निकर्ष जन्य सुखानां विपुरुषत्वं किंचित् कत्वं एव तावत् भवति इति यावत्तु आगमिका स्वीकुर्वन्ति किन्तु आवारकत्वमेभ्यः न स्वीक्रियते। तत्र श्रुतिः उदार्यते तस्यैवानन्दस्य अन्यानि भूतानि मात्राम् उपजीवन्ति अद्यापीति। अच्छा, अस्य अर्थरत्नावलीम् अवलोकयामः। पाठः परात् पराम् इति पाठः क्वचिदेव प्रसिद्धः। यतोहि अस्य अन्या काचित् टीका न वर्तते। सम्भवतया मनोरमायां परात् पराम् इत्येव अर्थः स्वीकृतः इत्येव पाठः स्वीकृतः। तत्र पाठभेदाः तत्र मातृकानां प्रतिमातृका भिन्नं भिन्नं तत्र वर्तते। पाठः परात् पराम् इति परापराम् इति इत्यपि अर्थः समीचीनः। सेतुवन्दे अत एवाहु काश्मीराः ईकारस्य बिन्दुविसर्गात्मनः शिवशक्त्योः सामरस्य रूपस्य स्वात्मत्वेन भावनायां परमानंद अनुभवः। तंत्रराज मनोरमाय ईकारस्य बिन्दुविसर्गात्मनः शिवशक्त्योः तत्र ईकारे बिन्दुः विसर्गश्च भवति इति काश्मीरकाणां मतम्। सामरस्य रूपस्य स्वात्मत्वेन भावनायां परमानन्दानुभवः। अत्र तु बिन्दुविसर्गयोः ऐक्यं भवति कस्मिंश्चित् सम्प्रदाय हयग्रीवसम्प्रदाय। अच्छा, व्यधिकरणे बहुव्रीहि तेन ईकारः उक्तः। तेन हि किमुक्तं भवति ईकाराक्षरविन्यासे कृते तदुपरि मायायां रचितायां स एव ईकाराक्षर ईकारो भवति। ईकाराक्षरविन्यासे कृते तदुपरि मायायां रचितायां स एव ईकारो भवति इत्यसौ ईकाराक्षरोद्धारः। तो ईकाराक्षरस्य विन्यासे कृते से तदुपरि मायायां रचितायां स एव ईकाराक्षर ईकारो इम्कारो भवति ईकारो भवति।
तत्र इकारो भवति सारात् सारां सारतरां सारात् सारतरामिति योऽयमुद्धृतो महाकामकलाख्यो बीजानामपि बीजात्मक ईकारः ससाराणां सारभूत सकलपुरुषार्थसाधकमन्त्रं महसां जन्मभूमिः परापरामिति स्थितिरूपाम् इत्यर्थः। अथवा पामराणाम् अपराणां कुलानाम् अकुलानां विश्रामो भवति। यत्र पामराणाम् अपराणां कुलानां यत्र विश्रमः भवति और सत्कुलीनानां पराणां यत्र आनन्दस्य स्व स्वभाव प्राप्तिर्भवति परमानन्दलक्षण शिवस्वभावाम् इत्यर्थः। अन्यच्च अनेन मूलविद्या बीजत्रयशिरोगतस्य माया अक्षरस्य महिमानम् उपवर्णितवान् इत्यर्थः। अन्यच्च तत्र अन्यत्र अर्थान्तरूहे यद्वा अन्येषां केषाञ्चित् मते एवं भवति। अद्यापि यस्याः न जानन्ति नपनागपि देवताः केयं कस्मात् कुकेनेति स्वरूपारूपभावना। तत्र ज्ञातृज्ञान ज्ञेय विभागात् परत्वात् परतरत्वात् अद्यापि यस्य इदङ्कारास्पदत्वेन देवताः मनागपि रूपं न जानन्ति। तो अत्र ये अज्ञातार्थे ये कस्मिन् ये मातृका इत्यस्मिन् किं कन् द्विधा व्याख्यान अल्पामातामात्रिका अज्ञातामातामात्रिका इति ईषदर्थं भवति। ईषद् अज्ञाते अर्थे मातृकाभिः सर्वं ज्ञायते, किन्तु यावत् दीक्षा न भवति तावत् मातृकां न जानाति। ये तद्वत् मातृकाणामपि सारम् अल्पामातामात्रिका अल्पामातामात्रिका अत्यन्तं बीजरूपा इत्यर्थः रहस्यमयी इत्यर्थः। अल्पामाता मातृका सूक्ष्म ज्ञाते अर्थे कैश्चित् अज्ञाते अर्थे मातृकायाम् कन् प्रत्यय अज्ञाते अर्थे इति प्रयुक्तमस्ति केषाञ्चित् मतं। तो तत्र अज्ञाते अर्थे मातृकाभिः यत् ज्ञाप्यते मातृकाणां शब्दवाक्य इत्यादि रूपेण मातृकाभिः यद् ज्ञायते तदेव सर्वो जना जानाति। मातृकां सर्वो जना न जानाति। प्रकाशादिवत् प्रकाशे प्रकाशः स्वयं दृश्यः न भवति, किन्तु प्रकाशेन यत्किमपि प्रकाश्यते तद्दृश्यं भवति। तो एवं प्रकाशं कोऽपि न जानाति, प्रकाशेन यत् प्रकाश्यते तत् सर्वो जनः जानाति। तो तर्हि एव प्रोक्तं यत् अद्यापि यस्याः न जानन्ति यस्याः जानन्ति न मनागपि देवता केयं कस्मात् क्व केनेति स्वरूपारूपभावनाम् अद्यापि स्वरूपा वा अरूपा वा क्व वा कुतस्मादागता वा मनाग् देवता अद्यापि न जानन्ति। तत्र केनोपनिषदि आख्यायिता वर्तते तन्न शशाक ज्ञातुं किमेतद् यक्षम् इति। तो यक्षस्य यथा तदानीं यक्षाः यदानीं यक्षरूपेण भगवती ब्रह्मविद्या तत्र येषां पुरतः आविर्भूता तदानीं देवताः तं यक्षं ज्ञातुं न परिचिनोतुं न शक्नुवन्। तद्वद् अद्यापि न जाने। कथम्? इन्द्रियाणाम् अविषयत्वात् अन्तःबहिकरणेन्द्रियेभ्यः अतीतत्वात् तत्प्रकाशकत्वात् इन्द्रियादीनां यः प्रकाशकः तत् इन्द्रियाणां विषयः भवितुं नार्हति। अद्यापि यस्या न जानन्ति न मनागपि देवताः एयं कस्मात् कुकेनेति स्वरूपा रूपभावम्। अस्याः पूर्णाहन्तायाः संविदात्मनः सम्बन्धि सत्तोपादानाधिकरणं सत्ता उपादाना अधिकरण सहकार्यादि मनाकीषद्योतनात्मकत्वात् देवताः करणानि उच्यन्ते। देवतानां तत्तद्देवतानां तत्तद्करणानाम् अनुग्राहका देवता। अनादौ संसारे चित्प्रकाशात्मनो महास्वामिनः सर्वदा परिगरदया वर्तमाना अपि इति अद्यापि अनादौ संसारे महास्वामिनः सनातनत्वात् इदानीमपि वर्तमानत्वात् अद्यापि इत्यर्थः। यच्छ्रुतिः स एव सन्तं न विजानन्ति देवाः। कथं न विजानन्ति इति अमुमर्थं प्रकाशयति
केयम् यस्य अस्याः का सत्ता कस्मात् किमुपादान क्व किमधिकरण केन सहकारिणा उदेति इयं स्वरूपारूपभावनां स्वरूपारूपभावनां स्वरूपा अरूपभावनां च इन्द्रियगोचराम् अनिन्द्रियगोचराम् उभयीमपि स्थितिं न जानन्ति इत्यर्थः। यादृक् उत त्वक् पश्यन्न ददर्शवाचम् उत तश्शृण्वन्न शृणोत्येनाम् उतो तस्मै अनभग्नं विसस्रे जायेव पत्य उशती सुवासाः। उततः पश्यन् न ददर्श वाचं। सर्वो जनः शृणोति एव किन्तु वाचां रहस्यं वाचां वाक् तत्त्वं न जानन्ति। उततः पश्यन् न ददर्श वाचम् अर्थतः पश्यन् उततः शृण्वन् न शृणोति वाचम्। शब्दशः शब्दतः शृण्वन्नपि न शृण्वन्ति और अर्थतः पश्यन्नपि न पश्यन्ति। यम भगवती वाग् अनुगृह्णाति तत्र उपनिषत्सु अन्यत्र यदा अन्यत्र प्रोक्तं यमैवैष बिभ्रणते तनुं सां तेनैव लप्यत एष आत्मा इत्यादिवत् यम उतो तस्मै तनवग्ं विसस्रे जाये उपत्योषति सुवास। आत्मनः रहस्यं नादबिन्द्वादकं शाब्दी अर्धीशिष्ट्यात्मकं रहस्यं भगवती संविदशक्तिः यं प्रति बिभ्रणोति तेनैव वाक् सम्यगधिगन्तुं शक्यते। अद्य एतावता विरमामः। स्वतः अस्य तृतीयस्य तृतीयं सप्तमः नवमम् अद्यापि यस्याः जानन्ति नमनागभिदेवता इत्यस्य स्वाध्यायः भविष्यति। ओम नमो हम पदार्थाय लोकानां सिद्धेतवे सच्चिदानंदरूपाय शिवाय परमात्मने। ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घनस्वात्मा परमार्थावभासिने। ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घनस्वात्मा परमार्थावभासिने। जय नारायण। अनंते संवद सिचने नम्मंत कामिचरेण नम्यन्ते स्वामी